अभिवादये, अहमस्मि गवीषद् द्विवेदी। यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। इस्राएल ईरान देशयोः मिथः 12 होराभ्यः संघर्षविरामपरा अस्ति सहमतिः। डोनाल्ड ट्रम्प इत्यसौ संघर्षविरामम् उद्घोषितवान्। असौ संसूचितवान् 6 होराभ्यन्तरे भवेत् शान्तेः समारम्भः। इस्लाम सहयोग संघटनं प्रति भारतस्य स्पष्टवचनं। भारतेन उक्तं जम्मूकाश्मीरक्षेत्रमस्ति भारतस्य अभिन्नमङ्गम्। पाकिस्तानदेशस्य प्रभावकारणेन तथ्यात्मकरूपेण असमीचीनां वार्तां करोति ओआईसी इति इस्लाम सहयोगी संघटनम्। सिन्धु इत्याख्यस्य अभियानस्य अन्तर्गतम् ईरान देशतः भारतीयानां स्वदेशानयनक्रमः प्रवर्तमानः। एतावता 2,000-अधिकाः भारतीयाः सुरक्षितरूपेण गृहं प्रति समानीताः। प्रत्यानीतेषु एकः श्रीलङ्कादेशस्य नागरिकः अपि अस्ति सम्मिलितः। कनिष्क विमानदुर्घटनायाः 40 वर्षपूर्तिः। भारत कैनेडा आयरलैंड देशैः श्रद्धाञ्जलिः प्रदत्ता। हरदीप सिंह पुरी आतंकवादं विरुध्य विश्वस्मिन् ऐक्यभावं कालापेक्षितं संसूचितवान्। ऋतुविभागेन कथितं भारतस्य उत्तर-पश्चिमवर्तेषु अनेकेषु क्षेत्रेषु प्रावृषः प्रवेशार्थं स्थितिः अनुकूला। गुजरात मध्यप्रदेशौ समेत्य अनेकेषु राज्येषु अतिवृष्ट्या जनजीवनमस्ति प्रभावितम्। अथ वार्ताः विस्तरेण। इस्राएल ईरान देशयोः मध्ये जायमानः संघर्षः सम्प्रति सम्पन्नप्रायः अस्ति। संयुक्तराज्यामेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः सोमवासरस्य रात्रौ उभयोः देशयोः मध्ये युद्धविरामगतसहमतेः घोषणां कृतवान्। असौ स्वीये जनसञ्चारपटले ट्रुथ इत्यत्र प्रबलतया कथितवान् यत् इस्राएल ईरान देशयोः मध्ये पूर्णसङ्घर्षविरामे सैद्धान्तिकरूपेण सहमतिः जाता, येन हि 12 दिवसीयस्य संघर्षस्य समाप्तिः भवेत् इति। संयुक्तराज्यामेरिकादेशस्य आक्रमणस्य अनन्तरम् ईरान देशेन बृहत् कार्याचरणं कृतमासीत्। ईरान देशेन कतर इराक देशयोः स्थिते संयुक्तराज्यामेरिका केन्द्रे आक्रमणं कृतमासीत्। दोहा इत्यत्र वायवीय प्रक्षेपास्त्रसंयन्त्रः तावत् सञ्चालितः अस्ति। कतर देशस्य राजधान्यां दोहा इत्यत्र विस्फोटध्वनिः श्रुतः आसीत्। तावत् कतर संयुक्तारबामीरात देशाभ्यां स्वीयं वायवीयक्षेत्रं पिहितं कृतम् अस्ति इति। ईरान इस्राएल देशयोः मिथः प्रवर्तमाने संघर्षे संयुक्तराज्यामेरिकादेशस्य प्रत्यक्षप्रवेशस्य पश्चात् सम्प्रति ईरान संयुक्तराज्यामेरिकादेशयोः परस्परं वाक्युद्धं समारब्धमासीत्। ईरान देशेन संयुक्तराज्यामेरिकादेशं प्रति समाह्वानं प्रकाशितमासीत् यत् पश्चिमवर्तिनि एशिया महाद्वीपे स्थितानि संयुक्तराज्यामेरिकीयसैन्यस्थलानि अधुना ईरान देशस्य सेनायाः चिह्ने भविष्यन्ति इति। संयुक्तराज्यामेरिका पक्षतः ईरान देशस्य परमाणुकेन्द्रेषु जातस्य बृहत्तमस्य वायवीयाक्रमणस्य अनन्तरम् ईरान देशस्य इदं वक्तव्यं समक्षमागतमासीत्। तत्र संयुक्तराज्यामेरिकादेशेन तेहरान स्थितस्य परमाणुकार्यक्रमस्य नाशनपरं वक्तव्यं सबलम् उपस्थापितमासीत्। एतानि आक्रमणानि आधृत्य अन्ताराष्ट्रियसमुदाये गभीरा चिन्ता प्रसृता अस्ति। विश्लेषकाणां कथनानुसारेण अनेन घटनाक्रमेण पश्चिमैशियावर्तिदेशानां स्थितिः अभद्रा भवितुमर्हति। ईरान देशस्य नेता खामेनेई इत्यसौ संयुक्तराज्यामेरिकादेशं प्रति तर्जनापूर्वकं कथितवान् आसीत् यत् संघर्षात् संयुक्तराज्यामेरिकादेशः दूरमेव तिष्ठेत्। तत्रैव ईरान देशस्य राष्ट्रपतिः मसूद पेजेश्कियान् इत्येषः अपि अवदत् यत् संयुक्तराज्यामेरिकादेशार्थं समुचितं कठोरं च प्रत्युत्तरं प्रदास्यते इति। इस्लामिक सहयोग संघटन पक्षतया कृताः भारत विरोधी टिप्पण्यः भारतेन एकतन्त्रेण निराकृताः।
भारतविरोधी टिप्पणीः तावत् भारतेन अनुचिताः तथ्यहीनाः च ख्यापिताः। विदेशमन्त्रालयेन स्पष्टतया कथितं यत् OIC अर्थात् इस्लामी सहयोग संघटनं भारतस्य आन्तरिकप्रकरणेषु टिप्पणीकरणार्थं कथमपि न अधिकारान् दत्ते। इस्लाम सहयोग संघटनं प्रति भारतस्य स्पष्टवचनमस्ति। भारतेन उक्तं जम्मूकाश्मीरक्षेत्रं भारतस्य अभिन्नम् अङ्गम् अस्ति इति। पश्चिमैशियावर्ती क्षेत्रे अभद्रां स्थितिम् आलक्ष्य भारतप्रशासनेन प्रचाल्यमानम् ऑपरेशन सिन्धु इत्याख्यम् अभियानम् अधुना तीव्रीभूतम्। अनेन अभियानेन सततं भारतीयनागरिकाः स्वदेशं प्रति समानीयन्ते। एतस्यां श्रृङ्खलायाम् आहत्य 3,200 संख्याकाः नागरिकाः भारतं प्राप्तवन्तः। ह्यः आगतेषु नागरिकेषु एकः नागरिकः श्रीलङ्कादेशस्य अपि अस्ति। तत्रैव इस्रायेल ईरान देशयोः संघर्षक्रमे इस्रायेल देशतः यात्रिणां प्रत्यानयनं प्रवर्तमानमस्ति इति। अन्ताराष्ट्रीय परमाणूर्जाभिकरणेन ईरान देशस्य स्थितिविषये आपत्कालिकम् उपवेशनं विहितमासीत्। अस्य अभिकरणस्य महानिदेशकः राफेल मारियानो ग्रॉसी इत्यसौ उपवेशने बोर्ड ऑफ गवर्नर्स इत्येतं समूहं सम्बोधितवान् आसीत्। महानिदेशकः एतस्मिन् प्रकरणे उक्तवान् आसीत् यत् ईरान इस्रायेल देशौ समेत्य पश्चिमैशियावर्तिदेशेभ्यः शान्तेः आवश्यकता अस्ति। ईरान इस्रायेल देशयोः जायमानस्य संघर्षस्य समाधानं युद्धेन नैव अपितु कूटनीत्या भवेत् इति अपि तेन उक्तमासीत्। We are meeting today in the midst of a serious conflict involving 3 IAEA member states, during which Iran's nuclear sites are coming under attack. The weight of this conflict risks collapsing the global nuclear non-proliferation regime. But there is still a path for diplomacy. We must take it. Otherwise, violence and destruction could reach unimaginable levels, and the global non-proliferation regime that has underpinned international security for more than half a century could crumble and fall. ICMAI इत्याख्यस्य भारतीयमूल्यलेखाकारसंस्थानस्य 12 राष्ट्रियदीक्षान्तसमारोहः नवदिल्लीस्थिते विज्ञानभवने सम्पन्नः। कार्यक्रमे एतस्मिन् मुख्यातिथित्वेन राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या उपस्थिता अभवत्। कार्यक्रमावधौ द्रौपदी मुर्मुवर्या छात्रेभ्यः पदकानि प्रशस्तिपत्राणि च प्रदत्तवती। राष्ट्रपतिपदासीना तत्र उक्तवती यत् भारते अभिलेखानाम् इतिवृत्तं पुरातनम् अस्ति। ICMAI इत्येतत् संस्थानं भारतं विकसितार्थव्यवस्थां निर्मातुं कर्तुं च महत्वपूर्णां भूमिकां निभालयितुं शक्नोति इति। The practice of accounting has a long history in India. Kautilya's Arthashastra offers detailed guidance on account keeping not only for the kingdom's treasury but also for its manufacturing units. It speaks of the cost factor too, and its lessons can be easily applied to today's governments and private corporations. Throughout history, accountants have enjoyed high esteem in our society. This institute is the largest cost and management accounting body in the world, with about 1 lakh qualified CMAs and around 5 lakh students pursuing the CMA course. It has also been nurturing talent, producing cost accounting professionals who help businesses achieve cost competitiveness. प्रधानमंत्री नरेंद्र मोदी ह्यः नवदिल्लीस्थिते तीनमूर्ति इत्याख्ये भवने प्रधानमंत्री संग्रहालयस्य अथ पुस्तकालय सोसाइटी इत्येतस्य 47तमस्य वार्षिकोपवेशनस्य अध्यक्षतां कृतवान्। उपवेशनावधौ प्रधानमंत्री कथितवान् यत् निखिले हि विश्वे संग्रहालयानां विशिष्टं महत्त्वमस्ति। एतदतिरिच्य ऐतिह्यस्य परिचयार्थं संग्रहालयानां स्थानं महनीयम् अस्ति। प्रधानमंत्री संग्रहालयेभ्यः प्रौद्योगिक्याः उपयोगस्य महत्त्वं प्रकाशितवान्। असौ देशस्य सर्वेषां संग्रहालयानाम् एकं व्यापकं राष्ट्रस्तरीयं दत्तांशं विकासयितुं प्रकाशितवान्।
राष्ट्रीय स्वयंसेवक संघस्य वार्षिकम् अखिल भारत प्रांत प्रचारकाणाम् उपवेशनम् एतस्मिन् वर्षे जुलै मासस्य चतुर्थे, पञ्चमे, षष्ठे च दिनाङ्केषु राजधान्यां नवदिल्ल्याम् आयोजितं भवेत्। उपवेशनमिदं दिल्ल्याम् एव स्थिते केशवकुञ्ज इत्याख्ये नवनिर्मिते संघकार्यालये भविष्यति। देशस्य सर्वेभ्यः प्रान्तेभ्यः प्रान्तप्रचारकाः, सहप्रान्तप्रचारकाः, क्षेत्रप्रचारकाः, सहक्षेत्रप्रचारकाः च तत्र उपस्थिताः भविष्यन्ति। संघटनस्य संरचनानुसारं देशे आहत्य 11 क्षेत्राणि अथ च 46 प्रान्ताः सन्ति। एतस्मिन् उपवेशने संघप्रेरितानां विविधसंघटनानाम् अखिल भारतीय संघटनमन्त्रिणः अपि सम्मिलिताः भविष्यन्ति। दिल्ली प्रशासनं सततं दिल्लीवासिभ्यः जनहितकार्याणि करोति। एतस्यां शृङ्खलायां दिल्ली प्रशासनम् ऐषमः प्रावृट्सत्रात् पूर्वं दिल्ल्यां सर्वेषां मार्गाणां परिष्करणं कुर्यात्। अनेन हि प्रावृषि दिल्लीवासिनः जलप्लवसमस्यया अथ दुर्घटनाभ्यः रक्षिताः भवेयुः। दिल्ली प्रशासनस्य मन्त्री परवेश वर्मा इत्यसौ कथितवान् यत् अस्माकं प्रशासनं दिल्ल्याः सर्वमार्गाणां परिष्करणं शीघ्रमेव कुर्यात् इति। कर्णाटकराज्यस्य पूर्वमुख्यमन्त्री BS येदियुरप्पा इत्येषः आवासविभागे विहितानाम् आवासानाम् आवण्टनसम्बन्धे भ्रष्टाचारप्रकरणे मुक्तकण्ठेन अप्रसन्नतां प्रकटितवान्। असौ मुख्यमन्त्रिणं सिद्धारमैया इत्येनम् आश्रित्य साक्षेपं निरूपितवान् यत् प्रकरणमिदं सायासं नैव प्रकाश्यते। असौ राज्यप्रशासनं भ्रष्टाचारगतनीतीः आलक्ष्य निन्दितवान्। जनानां च मनोगतविचारान् ज्ञातुं सम्पूर्णराज्यस्य भ्रमणं कर्तुं निर्णयं कृतवान् इति। आयरलैंड देशस्य कनिष्क विमान दुर्घटनायाः वार्षिक्यां केन्द्रीयमन्त्री हरदीप पुरी इत्येषः भारतीय प्रतिनिधिमण्डलेन सह मृतकेभ्यः श्रद्धाञ्जलिं प्रदत्तवान्। कॉर्क नगरस्य अहाकिस्ता मेमोरियल इत्येतस्मिन् स्मारकस्थले आयरलैंड देशस्य नैके नेतारः उपस्थिताः आसन्। ध्यातव्यमस्ति 85-90-तमे वर्षे जातायाम् एयर इंडिया समवायस्य दुर्घटनायां 29,300 संख्याकानां यात्रिणां मृत्युः जाता आसीत् इति। गुजरात राज्यस्य अनेकेषु जनपदेषु ऋतुविज्ञानविभागेन महती वृष्टिः अनुमिता अस्ति। अनेन सहैव ऋतुविभागः अत्यधिकं वृष्टिं समीक्ष्य मत्स्यजीविनः 5 दिनानि यावत् समुद्रतटे नैव गन्तुं परामर्शं प्रदत्तवान्। ऋतुविज्ञानविभागस्य अनुसारेण गुजरातक्षेत्रस्य अपि सौराष्ट्रस्य विविधेषु स्थलेषु अत्यधिकं वृष्टिः भविष्यति इति। अनेन हि कारणेन एतेभ्यः क्षेत्रेभ्यः पीतवार्णिकी, नारङ्गवार्णीया च सञ्चेतना प्रकाशिता अस्ति इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।